जातवेदसेषु न वामसो ममराति यतो निदहति वेदः स नः पश्यदति दुर्गाणि विश्वानामेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवी हुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतो कायतनया यशम्योः विश्वानि नो दुर्गः जातवेदः सिन्धुं न नावाधुरिताति पर्षि अग्नेयत्रिमन्मनसा गृणानोऽस्माकं बोध्य वितातनूना पृतनाजितहुंसः मानमुग्रमग्निहुं हुवेम परमात्सदस्तात् स नः पश्यदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीढ्यो अध्वर्यषु सना च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुभं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसा नो वैष्णवीं लोकैह मादयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्।